प्रसन्नश्च प्रसादश्च पवित्रम् सर्वपावनः गुहः कान्तो निजः सर्गः सत्कृतश्च युगाधिपः कृपाविष्टः पद्मपाणिरमूर्तिर्जगदाश्रयः पद्मनाभो निराकारो निर्लिप्तः पुरुषोत्तमः कृपाकरः जगद्व्यापी श्रीकरः शङ्खशोभितः समुद्रकोटिगम्भीरो देवता प्रीतिदः सदा पद्मनाभो महागर्भो गोचर्मवसनो हरिः पतितजनसम्त्राता पतितजनरक्षकः धाता शक्रश्च विष्णुश्च कालो ब्रह्मा पितामहः ईश्वरः परमः कृष्णः सहायः वासवोमरः सुरपतिर्भूतपतिर्ब्रह्मचारी पुरन्दरः आकाशो वायुमूर्तिश्च ब्रह्ममूर्तिर्जले स्थितः ब्रह्मा विष्णुर्दृष्टिपालः परमोऽमृतदायकः परमानन्दसम्पूर्णः पुण्यदेहः परायणः श्रीकृष्णः करुणासिन्धुः प्राणबन्धुः प्रियम्वदः श्रीदामसूदामबन्धुर्दया सिन्धुः कृपामयः